द्वितीयस्कन्धः अथ चतुर्विंशोऽध्यायः 24th chapter from श्लोका 26 चावतीर्णं त्रियुगम् आज्ञाय विबुधर्षभम् विविक्त उपसंगम्य प्रणम्य समभाषत अहोपापच्यमानानाम् निरये स्वैरमङ्गलैः कालेन भूयसा नूनम् प्रसीदन्तीह देवताः बहुजन्म विपक्वेन सम्यग् योग समाधिना द्रष्टुं यतन्ते यतयः पुण्यागारेषु यत्पदम् स एव भगवानद्य हेलनं न गणय्यनः गृहेषु जातो ग्राम्याणाम् यस्वानां पक्षपोषणः इयं वाक्यमृतं कर्तुम् अवतीर्णोऽसि मे गृहे चिकीर्षुर्भगवान् ज्ञानम् भक्तानां मानवर्धनः कान्येव तेभिरूपाणि
भगवन्तव यानि यानि च रोचन्ते प्रजनानाम् अरूपिणः स्वां सूरिभिस्तत्त्वबुभुत्सयाद्धा तदा विवादार्हणपादपीठम् ऐश्वर्यवैराग्य यशोवबोधव्रीर्यक्रिया उत्तमहं प्रपद्ये प्रधानं पौरुषं महान्तम् कालं कविं त्रिवृतं लोकपालम् आत्मानुभूत्यानुगतः प्रपञ्चम् स्वच्छन्दशक्तिं कपिलं प्रपद्ये आत्माभिपृच्छेद्य पतिं प्रजानाम् त्वयावतीर्णार्न उताप्तकामः परिव्रजत् पदवीम् आस्थितोऽहम् तरिष्ये त्वां हृदि युञ्जन् विशोकः श्रीभगवानुवाच मया प्रोक्तं हि लोकस्य प्रमाणं सत्यलौकिके अथा जनिमया तुभ्यम् यदवोचमृतं मुने श्रीभगवानुवाच
अन्ये लोकेऽस्मिन् मुमुक्षूणां दुराशयात् प्रसङ्ख्यानाय तत्त्वानां सम्मतायात्मदर्शने एष आत्मपथो व्यक्तः कालेन भूयसा संप्रवर्तयितुं देहम् इमं विद्धि मया भृतम् गच्छ कामं मया पृष्टः मयि सन्न्यस्तकर्मणा जित्वा तु दुर्जयं मृत्युम् अमृतत्वाय मां भज माम् आत्मानं स्वयं ज्योतिः सर्वभूतगुहाशयम् आत्मन्येवात्मना वीक्ष्य शोको भयमृच्छसि मात्र आध्यात्मिकीं विद्याम् समनीं सर्वकर्मणाम् विकरिष्ये यया चासौ अयं चातितरिष्यति मैत्रेय उवाच एवं समुदितस्तेन कपिलेन प्रजापतिः दक्षिणीकृत्य तं प्रीतः वनमेव जगामः
अस्थितो मौनम् आत्मैकशरणो मुनिः निस्सङ्गो व्यचरक्षोणीम् अनग्निरनिकेतनः निस्सङ्गो व्यचरक्षोणीम् अनग्निरनिकेतनः अनग्निरनिकेतनः मनो ब्रह्मणि युञ्जानः यत्तत्सदसतः परम् गुणावभासे विगुण एकभक्त्यानुभाविते मनो ब्रह्मणि युञ्जानः निरहङ्कृतिर्निर्ममश्च निर्द्वन्द्वः समदृक्स्वदृक् प्रत्यक् प्रशान्त धीर्धीरः प्रशान्तोर्निरिवोदधिः वासुदेवे भगवती सर्वज्ञे प्रत्यगात्मनि परेण भक्तिभावेन लब्धात्मा मुक्तबन्धनः आत्मानं सर्वभूतेषु भगवन्तम् अवस्थितम् अपश्यत् सर्वभूतानि भगवत्यपि च आत्मनि इच्छाद्वेषविहीनेन
समचेतसा भगवद्भक्तियुक्तेन प्राप्ता भागवती गतिः